खड्गं चक्रगदेषु चापपरिघां शूलं मुसुण्डिं शिरः शङ्खां सन्ददतिं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमासपाददशकां सेवे महाकालिकां यामास्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभाम् अक्षस्रपरशुम्भदेशकुलिसां पद्मं धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजां घण्टां सुराभाजनां शूलां पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे शैरिव मर्दनीमिमा लक्ष्मीं सरोजस्थितां घण्टाशूलहराणि शङ्खमुदले चक्रं धनुं सायकां हस्तार्जय ददतिं घनान्तविलसा शीतांशतोर्यप्रभां गौरी देहसमुद्भवां त्रिजगता आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दनीम् ॐ भूर्भुवः स्वः महादेव्यै नमः। गन्धाक्षतपुष्पाणिं समर्पयामि।